ఓం శ్రీ గణేశాయ నమః. ఓం శ్రీ మాత్రే నమః. సౌందర్య లహరి. శివః శైత్యాయుక్తో యది భవతి శక్తః ప్రభవితుం న చేదేవం దేవో న ఖలు కుశలః స్పందితుమపి అతస్త్వామారాధ్యాం హరిహర విరించాదిభిరపి ప్రణంతుం స్తోతుం వా కథమకృత పుణ్యః ప్రభవతి తనీయాం సంపాంసుం తవ చరణ పంకేరుహ భవం విరించిన్ సంచిన్వన్ విరచయతి లోకాన వికలం వహాత్యేనం సౌరిః కథమపి సహస్రేణ శిరసాం హరః సంక్షుద్ధైన్యం భజతి వసితో ధూళన విధిం అవిద్యానామంతా స్థిమిరమిహిరద్వీపనగరీ జడానాం చైతన్యాస్తబకమకరందశ్రుతిచరీ దరిద్రాణాం చింతామణి గుణనికా జన్మజలధౌ నిమగ్నానం దంష్ట్రా మురరిపువరాహస్య భవతి త్వదన్యః పాణిభ్యాం అభయవరదో దైవతగణః త్వమేక నైవాసి ప్రకటితవరాభీత్యభినయ భయాత్రాతుం ధాతుం ఫలమపి చ వాంఛాసమధికం శరణ్యే లోకానాం తవ హి చరణావేవ నిపుణౌ హరిస్త్వామారాధ్య ప్రణత జన సౌభాగ్య జననీం పురాణారే భూత్వా పురరిపుమపి క్షోభమనయత్ స్వరూపీ త్వాం నత్వా రతినయన లేహ్యేన వపుషా మునీనామప్యంతః ప్రభవతి మోహాయ మహతాం ధనుః పుష్పం మౌర్వీ మధుకరమయీ పంచవిసికాః వసంతః సామంతో మలయమరుదాయో ధనరథः తథాప్యేకः సర్వం హిమగిరిసుతే కామపి కృపాం అపాంగాప్తే లబ్ధ్వా జగదిదమనంగో విజయతే క్వణత్కాంచీదామ కరికలభకుంభస్తననత పరీక్షీణా మధ్యే పరిణత శరచంద్రవదన ధనుర్బాణాన్ పాంసం శృణిమపి దధానా కరతలైః పురస్తాదాస్తం నః పురమదితురాహో పురుషికా సుధా సింధోర్మధ్యే సురవిటపి వాటీ పరివృతే మణిద్వీపో నీపో పవనవతి చింతామణి గృహే శివాకారే మంచే పరమశివ పర్యంక నిలయాం భజంతి త్వం ధన్యాః కతిచన చిదానందలహరీం మహీమూలాధారే కమపి మణిపూరే హుతవహం స్థితం స్వాధిష్టానే హృది మరుతమాకాశముపరి మనోపి భ్రూమధ్యే సకలమపి భిత్వా కులపథం సహస్రారే పద్మే సహరహసి పత్యా విహరసే సుధాధారాసారైః చరణయుగళాంతర్విగళితైః ప్రపంచం సించంతి పునరపి రసామ్నాయమహసః అవాప్య స్వాం భూమిం భుజగనిభమద్యుష్టవలయం స్వమాత్మానం కృత్వా స్వపిశికులకుండే కుహరిణి చతుర్భిః శ్రీకంఠైః శివయువతిభిః పంచభిరపి ప్రభిన్నాభిः శంభో నవభిరపి మూలా ప్రకృతిభిः చతుశ్చత్వారింశత్ వసుదళకళాస్రాత్రివలయ త్రిరేఖాభిः సార్ధం తవ శరణకోణాః పరిణతాః त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं
कवीन्द्रः कल्पन्ते कथमपि विरञ्ची प्रभृतयः यदा लोकोत्सुक्यात् अमरलना यान्ति मनसा तपोभिदृष्पापम् अपि गिरिससायुज्य पदवीं नरं वर्षीयांसं नयन विरसं नर्मसुजडं तवापाङ्गलोके पतितमनुधावन्ति सतसः गलद्वेणीबन्धाः कुचकलसविस्रस्तसिचयाः हठात् त्रुट्यत्काञ्चो विगलितदुकूला युवतयः क्षितो षट्पञ्चाशात् द्विसमधिकपञ्चाशदुदके हुतासे द्वाषष्टिः चतुरधिकपञ्चाशदनिले दिवि द्विषट्त्रिंशत् मनसि च चतुष्षष्टिरिति ये मयूखास्तेषामप्युपरि तव पादाम्बुजयुगम् शरज्योत्स्नाशुद्धां शशियुतजटाजूटमकुटां वरात्रासात्राणा स्फटिकगुटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिवां सतां सन्निदधते मधुक्षीरा द्राक्ष मधुरिमधुरीणः पणितयः कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवति विरिञ्ची प्रेयस्याः तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिः विदधति सतां रञ्जनममी सवेत्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वसिन्याद्याभिस्त्वां सहजननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणी श्रीसरणिभिः दिवां सर्वमूर्विम् अरुणिमनिमग्ना स्मरति यः भवन्त्यस्यात्रस्य ध्वनहरिणशालीननयनाः सहोर्वस्यावस्याः कति कति न गीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचयुगमदस्तस्य तदधो हरार्धं जायेद्यो हरमहिषिते मन्मथकलां ससद्यः संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमप्यासु भ्रमयति रवीन्दुस्तनयुगाम् किरन्तीमङ्गेभ्यः किरणनिकुरम्बामृतरसं हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वराप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया तटिल्लेका तन्वीं तपनशशि वैश्वानरमयीम् निषण्णां षण्णामप्युपरि तव कमलां तव कलां महापद्माटव्यां मृदितमलमायेन मनसा महान्तः पश्यन्तो ददति परमाह्लादलहरीं भवानी त्वां दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानी त्वमिति यः तदैव त्वं तस्मै दिशसि निज सायुज्य पदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदां त्वया हृत्वा वामं
वपुरपरितृप्तेन मनसा शरीरार्धं सिंहोः अपरमपि शङ्के हृतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडालमकुटं जगत्सूते धाता हरिरवति रुद्रक्षपयते तिरस्कुर्वन्नेतत् स्वमपि वपुरी सस्थिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवः तवाज्ञामालम्ब्य क्षणचलितयोर्भूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तदा हि त्वत्पादो द्वहनमणिपीठस्य निकटे स्थिता ह्येते सस्वत् मुकुलितकरोत्तं समकुटाः विरञ्ची पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनासो भजति धनदो याति निधनं वितन्द्री माहेन्द्री विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पः शिल्पं सकलमपि मुद्रा विरचना गतिः प्रादक्षिण्या क्रमणमसनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्यापर्यायः तव भवतु यन्मे विलसितम् सुधामप्यास्वाद्य प्रतिभयजरामृत्युहरिणीं विपद्यन्ते विश्वे विधिशतमखाद्यादिविशदः कराळं यक्षेल्वं कबलितवतः कालकलन न सिंहोस्तन्मूलं तव जननि ताटङ्कमहिमा किरीटं वैरिञ्चं परिहरपुरः कैटभविदः कठोरे कुटीरे स्खलसि जहि जम्भारिमकुटं प्रणम्रे स्वेतेषु प्रसभमुपयातस्य भवनं भवस्याभ्युस्थाने तव परिजनोऽन्तिर्विजयते स्वदेहोद्भूताभिः घृणिभिरणिमाद्याभिरभितः निषेव्ये नित्ये त्वाम् अहमिति सदा भावयति यः किमाचर्यं तस्य त्रिनयन समुद्धिं तृणयतः महासंवर्ताग्निः विरचयति नीराजनविधिम् चतुष्षष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनं स्थितस्ततः सिद्धि प्रसवपरतन्त्रैः पशुपतिः पुनः स्वनिर्बन्धात् अखिलपुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरदिदं शिवशक्तिः कामः क्षितिरधरविस्सीतकिरणः स्मरोऽहं सचक्रः तदनुजपरामारहरयः अमीहृल्लेखाभिः तिसृभिरवसानेषु घटिताः भजन्ते वर्णास्ते तव जननि नामायवताम् स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनोः निधायैके नीचे निरवधि महाभोगरसिकाः भजन्ति त्वं चिन्तामणि गुणनिबद्धाक्षवलयाः शिवग्नो जुह्वन्तः सुरविघृतधाराहुतिशतैः शरीरत्वं शम्भोः शशिमिहरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषाशेषी त्वयमुभयसाधारणतया स्थितः सम्बन्धो वां समरसपरानन्दपरयोः मनस्त्वं व्योमत्वं
मरुदसि मरुत्सारथिरसि त्वमापस्त्वं भूमिः त्वयि परिणतायं न हि परं त्वमेवास्मात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयवति भावेन बिभृशे तवाज्ञाचक्रस्थं तपनससि कोटिद्युतिधरं परं सिंहं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशि शुचि नाम विषये निरालोके लोके निवसति हि भालोकभुवने विशुद्धौ ते शुद्ध स्फटिकविशदं व्योमजनकं शिवं सेवे देवीम् अपि शिवसमाना व्यवसितां ययोः कान्त्या यान्त्याः शशिकिरणसारूप्य सरणेः विधूतान्तर्ध्वान्ता विलसति चकोरीव जगतिं समुन्निलत्संवित्कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदालापादष्टा दशगुणितविद्या परिणतिः यथा दत्ते दोषात् गुणमखिल पद्यपय इव तव स्वादिष्टानेहु तवहमधिष्ठाय निरतं तमीडे संवर्तं जननि महतीं तां च समयां यदा लोके लोकान् दहति महती क्रोधकलिते दयाद्राया दृष्टिः शिशिरमुपचारं रचयति तडित्वं तं सेत्या तिमिरपरिपन्थिस्फुरणया स्फुरन्नानारत्ना भरणपरनाथेन्द्रधनुषं तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनं तवाधारे मूले सहसमयया लास्यपरया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उमाभ्यामेताभ्याम् उदयविधिमुद्दिश्य दयया सनाथाभ्यं यज्ञे जनकजननी मज्जगदिदं गतेर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीडे यच्छाया चूर्णशबलं चन्द्रशकलं धनुः सौनासीरं किमति न निभ्नाति दिशनाम् धुनोतु द्वां नः स्तुलिततलितेन्दीवरवनं घनास्निग्धं श्लक्ष्णं चिकुरनिकुरम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन् मन्ये वलमथनवाटी विटपीनां तनोतु क्षेमं नः तव वदन सौन्दर्यलहरी परिवाहस्तोत्रः सरणिरीव सीमन्तसरणिः वहन्ति सिन्धूरं प्रबलकबरी भारतिमिरा द्विषां बृन्दैर्वन्दीकृतमिव नवीनार्ककिरणम् हराळाह्यै स्वाभाव्यात् अलिकलभः श्रीभिरलकैः परीतं ते वक्त्रं परिहसति पङ्केरुहरुचिं दरस्मेरे यस्मिन् दशनरुचि किञ्जल्करुचिरे सुगन्धो माद्यन्ति स्मरदहनचक्षुर्मधुलिहः ललाटं लावण्या द्युतिविमलमाभाति तव यत् द्वितीयं तन्मन्ये मुकुटघटितं चन्द्रशकलं विपर्यासन्यासात् उभयमपि सम्भूय च मिथः सुधालेपस्यूतिः परिणमतिराकाहिमकरः भ्रुवो भुग्ने किञ्चित्
भुवनभयभङ्गव्यसनिनि त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणं धनुर्मन्ये सव्ये तरकरगृहीतं रतिपतेः प्रकोष्ठे मौष्टौ च स्थगयति निगूढान्तरमुमे अहसूते सव्यं तव नयनमर्कात्मकतया क्रियामं वामन्ते सृजति रजनीनायकतया तृतीया ते दृष्टिः दरदलितहेमाम्बुजरुचिः समाधत्ते सन्ध्यां दिवसनिशयोरन्तरचरीं विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयैः कृपाधारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगरविस्तारविजया ध्रुवं तत्तन्नामा व्यवहरणयोग्या विजयते कवीनां सन्दर्भा स्तबकमकरन्दैकरसिकं कटाक्षाव्याक्षेपा भ्रमरकलभो कर्णयुगळम् अमुञ्चन्तो दृष्ट्वा तव नवरसास्वादतरलौ असूया संसर्गात् अलिकनयनं किञ्चिदरुणं शिवे शृङ्गारार्द्रा तदितरजने कुत्सनपरा सरोषा गङ्गायां गिरिसनयने विस्मयवती हराहिभ्यो भीता सरसिरुह सौभाग्यजननी सखीषु स्मेराते मयि जननि दृष्टिः सकरुणा गते कर्ण्याभ्यर्णं गरुत इव पक्ष्माणि ददति पुराम्भे तुच्चित्ता प्रसमरसविद्रावणफले इमे नेत्रे गोत्रा धरपतिकुलोत्तं सकलिके तवाकर्णा कृष्टा स्मरसरविलासं कलयतः विभक्ता त्रैवर्ण्यं व्यतिकलितलीलाञ्जनतया विभाति त्वन्नेत्र त्रितयमिदामी सा नदयते पुनः स्पृष्टं देवान् द्रुहिण हरिरुद्रानुपरतान् रजस्तत्त्वं बिभ्रत् तम इति गुणानां त्रयमिव पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैः अरुणधवलास्यामरुचिभिः नदस्सोनो गङ्गा तपनतनयेति ध्रुवमयीं त्रयाणां तीर्थानाम् उपनयसि सम्भेदमनघं निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्याहुष्यन्तो धरणिधरराजन्यतनये त्वदुन्मेषाज्जातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिहृतिनिमेषास्तव दृशः तवापर्णे कर्णे जपनयनपै शून्यचकिताः निलीयन्ते तु ये नियतमनिमेषाः सपरिकाः इयं च श्रीर्बद्धच्छदपुटकवाटं कुवलयं जहाति प्रत्यूषे निशि च विघटय्या प्रविशति दृशाध्राघीयस्य दरदलितनीलोत्पलरुचा दवीयां सुदीनं स्वपय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिर्यता वने वा हर्म्येव समकरनिपातो हिमकरः अराळन्ते पाळीयुगलमगराजन्यतनये न केशामाधत्ते कुसुमशरकोदण्डकुतुकम् तिरच्चीनो यत्र
श्रवणपथमुल्लङ्घ्य विलसन् अपाङ्गाव्यासङ्गो दिशति सरसन्धानधिषणाम् स्फुरद्धण्डा भोगा प्रतिफलितताटङ्कयुगलं चक्रं मन्ये तव मुखमिदं मन्मथरथम् यमारुह्याद्रोह्य त्यवनिरथमार्केन्दुचरणं महावीरो मारः प्रमथपतये सज्जितवते सरस्वत्या सूक्तिः अमृतलहरि कौसलहरिः पिबन्त्या सर्वाणि श्रवणचुलकाभ्यामविरलं चमत्काराश्लाघा चलितशिरसः कुण्डलगणो झणत्कारैस्तारैः प्रतिवचनमाचष्ट युवते असौ नांसावंशः तुहिनगिरिवंशध्वजपटे त्वदीयो नेदीयः फलतु फलमस्माकमुचितं वहत्यन्तर्मुक्ताः शिशिरकरनिःश्वासगलिताः समुर्जायस्तासां बहिरपि सा मुक्ता मणिधरः प्रकृत्या रक्तायाः तव सुदति दन्तच्चदरुचेः प्रवक्षे सादृश्यं जनयतु फलं विद्रुमलता न बिम्बं त्वद्बिम्ब प्रतिफलनरागादरुणितं तुलामध्यारूढुं कथमिव न लज्जेत कलया स्मितज्योत्स्नाजालं तव वदनचन्द्रस्य पिबतां चकोराणामासीत् अतिरसतया चिञ्चुजडिमाम् अतस्ते सीतांसो अमृतलहरीम् आम्लरुचयः पिबन्ति स्वच्छन्दं निशि निशि भृशं काञ्चिकधिया अविश्रान्तं प्रेक्षुः गुणगणकथाम्रेडन जपा पुष्पच्छाया तव जननि जिह्वा जयति सा यदाग्रासीनायाः स्फटिकदृशदच्चच्च विमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा रणे जित्वा दैत्यान् अपहृतशिरस्त्रैः कवचिभिः निवृत्तैः चण्डांसा त्रिपुरहर निर्माल्य विमुखैः विशाखेन्द्रोपेन्द्रैः शशविसिदकर्पूरसकलाः विलीयन्ते मातः तव वदनताम्बूलकबलाः विपञ्च्या गायन्ति विविधमपदानं पशुपतेः त्वयारब्धे वक्तुं चलितशिरसा साधुवचने त्वदीयैर्माधुर्यैः अपलपिततन्त्रीकलरवां निजां वीणां वाणी निचुलयति चूलेन निभृतं कराग्रेण स्पृष्टं तुहिनगिरिना वत्सलतया गिरीशेनोदस्तं मुहुरधरपानाकुलतया कराग्राह्यं शम्भोः मुखमुकुरवृत्तं गिरिसुते कथं कारं ब्रूमः तव चुबकमौपम्यरहितं भुजाश्लेषान्नित्यं पुरदमयुतुः कण्टकवती तव ग्रीवा धत्ते मुखकमलनालाश्रियमियं स्वतः श्वेता कालागरु बहुलजम्बालमलिन मृणालीलालित्यं वाहति यददोहारलतिका गले रेकास्तिस्रो गतिगमकगीतैकनिपुणे विवाहाव्यानद्धा प्रगुणगुणसङ्ख्या प्रतिभुवः विराजन्ते नानाविधमधुररागाकरभुवां त्रयाणां ग्रामाणां स्थितिनियमसीमानयवते मृणाली मृद्वीनां तव भुजलतानां चतस्रुणां
चतुर्भिः सौन्दर्यं सरसिजभवा सौतिवदनैः नकेभ्यः सन्त्रस्यन् प्रथममदनादन्धकरिपोः चतुर्णां शीर्षाणां सममभयहस्तार्पणधिया नखानामुद्योक्तैः नवनलिनरागं विहसतां कराणं ते कान्तिं कथय कथयामः कदमुमे कयाचिद्वा साम्यं भजतु कलया हन्तकमलं यदि क्रीडा लक्ष्मी चरणतललाक्षारसचणम् समं देवी स्कन्दाद्वीपवदनपीतं स्तनयुगं तवेदं नः खेदं हरतु सततं प्रस्नुतमुखं यदा लाक्याशङ्काकुलित हृदयो हासजनकः स्वकुम्भौ हेरम्बः परिमृशति हस्तेन झटितिम् अमुङ्क्ते वक्षोजा अमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दो नगपतिपताके मनसिनः पिबन्तौ तौ यस्मात् अवधितवधू सङ्गरसिको कुमारावद्यापि द्विरदवदना क्रौञ्चदलनो वहत्यम्बस्तम्भेरमदनुजकुम्भप्रकृतिभिः समारब्धं मुक्तमणिभिरमलां हारलतिकां कुचाभोगो बिम्बादररुचिभिरन्तः सबलितां प्रतापव्यामिश्रा पुरदमयितु कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधर कन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशुरास्वाद्य तव यत् कवीनां प्रौढानाम् अजनिकमनीयः कवयिता हरक्रोधज्वालावलिभिरवलीढेन वपुषा गभीरे तेनाभि सरसि कृतसङ्गो मनसिजः समुत्तस्थौ तस्मात् अचलतनये धूमलतिका जनास्तां जानीते तव जननि रोमावलिरितिं यदेतत्कालिन्दी तनुतरतरङ्गाकृतिशिवे कृशे मध्ये किञ्चित् जननि तव यद्भाति सुधियाम् विमर्धादन्योन्यं कुचकलशयोरन्तरगतं तनुभूतं व्योमा प्रविशदिवनाभिं कुहरणीं स्थिरो गङ्गावर्तः सनमुकुलरोमावलिलता कलावालं कुन्दं कुसुमशरतेजोहुतभुजः रतेर्लीलागारम् किमपि तव नाभिर्गिरिसुते बेलद्वारं सिद्धेः गिरिशनयनानं विजयते निसर्गक्षीणस्य स्तनतटभरेणाक्लमजुषो न मन्मूर्तेर्नारी तिलकसनकैस्तृच्युत इव चिरन्ते मध्यस्य त्रुटिति तटिनी तीरतरुणा समावस्तस्तेम्नो भवतु कुशलं शैलतनये कुचौ साध्यसिज्यत्तटघटितकूर्पासविदुरं कषन्तो दुर्मूले कनककलशाभुं कलयतः तव त्रातुं भङ्गात् अलमिति वलाग्नं तनुभुवा त्रिधानद्धं देवी त्रिवलवलीवल्लिभिरिव त्रिधानद्धं देवी त्रिवलवलीवल्लिभिरिव गुरुत्वं विस्तारं क्षितिधरपतिः पार्वती निजात्
नितम्बादाच्छिद्य त्वयि हरणरूपेण निददे अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमतीं नितम्ब प्राग्भारः स्थगयति लघुत्वं नयति च करेन्द्राणां सुन्दान् कनककदलीं काण्डपटलीम् उभाभ्यामुरुभ्याम् उभयमपि निर्जित्य भवति सुवृत्ताभ्यां पत्युः प्रणतिकठिनाभ्यां गिरिसुते विधिज्ञे जानुभ्यां विबुधकरिकुम्भद्वयमसि हराजेतुं रुद्रं द्विगुणशरगर्भो गिरिसुते निषङ्गे जङ्घेते विषमविसखो भाडमकृता यदग्रे दुरुष्यन्ते दशसरफलः पादयुगळि नखाग्राच्छद्मानः स्फुरमकुटसाणैकनिशिताः श्रुतीनां मूर्धानो ददति तव यौसे करतया ममाप्येता मातः शिशरिदयया देहि चरणो ययोः पाद्यं पादः पशुपतिजटाजूटतटिनी ययोर्लाक्षा लक्ष्मीः अरुणहरिचूडामणिरुचिः नमो वाकं ब्रूमो नयनरमणीयाय पदयोः तवास्मै द्वन्द्वाय स्फुटरुचिरसालक्तकवते असूयत्यन्तं यदभिहननाय स्पृहयते पशूनामीशानः प्रमदवनकिङ्केलितरवे वृषां कृत्वा गोत्रास्खलनमदवैलक्षणमिदं ललाटे भर्तारं चरणकमले ताडयति ते चिरादन्तशल्यं दहनकृतमुन्मूलितवता तुलाकोटिक्वाणैः किलितमीशानरिपुणा हिमानि हन्तव्यं हिमगिरिनिवासैकचतुरो निशायां निद्राणं निशिचरमभागे च विशदो वरं लक्ष्मीपात्रं श्रियमतिसृजन्तौ समयिनां सरोजं त्वत्पादौ जननि जय तच्चित्रमिह किं पदन्ते कीर्तीनां प्रप्रथमपदां देवी विपदां कथं नीतं सद्भिः कठिनकमटे कर्परतुलाम् कथं वा पाणिभ्याम् उपयमनकाले पुरभिधा यदा दायान्यस्तं दृशति दयमानेन मनसा नखैर्नाकाश्रीणां करकमलसङ्कोचशिशिभिः तरूणां दिव्यानां हसति युवते चण्डिचरणो फलानि स्वस्तेभ्यः किसलयकराग्रेण ददतां दरिद्रेभ्यो भद्रां श्रियमनिसमाह्नाय ददतौ तदानीं दीनेभ्यः श्रियमनिसमासानुसदृशीम् अमन्दं सौन्दर्या प्रकरमकरन्दं विकिरति तवास्मिन् मन्दार स्तबगसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणे षट्चरणताम् पदन्यासा क्रीडा परिचयमिवारब्धुमनसः स्खलन्तस्ते केलं भवनकलहंसा न जहति अतस्ते सां शिक्षां सुभगमणिमञ्जीररणितं चलादाचक्षाणां चरणकमलं चारुचरिते गतास्ते मञ्चत्वं द्रुहिण हरिरुद्रेश्वरभृतः
शिवः स्वच्छच्छाया कपटघटिता प्रच्छदपटः त्वदीयानां भासं प्रतिफलनरागारुणतया शरीरी शृङ्गारो रस इव दृशां दुग्धिकुतुकम् अराळाकेशेषु प्रकृतिसरला मन्दहसिते शिरीषाभाचित्ते दृशदुपलशोभा कुचतटे वृषं तन्वी मध्ये पृदुरुरसिजारोहविषये जगत्रातुं शम्भोः जयति करुणा काचिदरुणा कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयं कलाभिः कर्पूरैः मरकतकरण्डं निबिडितम् अतस्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरं विधुर्भूयो भूयो निबडयति नूनं तव कृते पुरारातेरन्तः पुरमतितत्त्वच्चरणयोः सपर्यामर्यादा तरलकरणानामसुलभा तथा ह्येते नीताः शतमकमुखाः सिद्धिमतुलां तव द्वारोपान्तस्थितिभिरणिमाध्याभिरमराः कलात्रं वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्यः को वा न भवति पथिकैरपि धनैः महादेवं हित्वा तव सति सति नामचरमे कुचाभ्यामसङ्गः कुरवकतरोरप्यसुलभः गिरामाहुर्देवीं गृहिण गृहिणीमागमविदो हरेः पत्नीं पद्मां हरसहचरीमद्रितनयां तुरीया कापि त्वं दुरिधिगमनिस्सीममहिमा महामाया विश्वं भ्रमयसि परब्रह्ममहिषी कदा काले मातः कथय कलितालत्तकरसं पिबेयं विद्यार्थी तव चरणनिर्नेजनजलं प्रकृत्या मूकानाम् अपि च कविताकारणतया कदा धत्ते वाणी मुखकमलताम्बूलरसताम् सरस्वत्या लक्ष्म्या विधिहरि सपत्नो विहरते रतेः पातिव्रत्यं शिथिलयति रम्येण वपुषा चिरञ्जीवन्नेव क्षपितपशुपाशव्यतिकरः परानन्दाभिज्ञं रसयति रसं त्वद्भजनवान् प्रदीपाज्वालाभिः दिवसरकरनीराजनविधिः सुधासूते चन्द्रोपलजललवैराग्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणं त्वदीयाभिर्वाग्भिः तव जननि वाचा स्तुतिरियं त्वदीयाभिर्वाग्भिः तव जननि वाचा स्तुतिरियं ఇది శంకరాచార్యుల విరచితమైన సౌందర్యలహరి స్తోత్రం సంపూర్ణం. శివానందలహరి కళాభ్యాం చూడాలంకృతశశికళాభ్యాం నిజతపః ఫలాభ్యాం భక్తేషు ప్రకటితఫలాభ్యాం భవతు మే శివాభ్యామస్తోకా త్రిభువన శివాభ్యాం హృది పునర్భవాభ్యామానందస్ఫురతనుభవాభ్యాం నతిరియం. ఇది శంకరాచార్యుల విరచితమైన శివానందలహరి స్తోత్రం సంపూర్ణం. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.